सर्वेभ्यो नमो नमः। भवतां समेषां ईपीजी पाठशाला परियोजनायां सुस्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः राष्ट्रीयसंस्कृतसंस्थानस्य वेदव्यासपरिसरे व्याकरणविभागे अध्यापयन्नस्मि। अधुना शितुक् नमोह्रस्वादचिङ्गमुन्नित्यं पुमक्कय्यं परे इति इमानि त्रीणि सूत्राण्यधिकृत्य पाठे अस्मिन् युष्मान् बोधयितुमहम् इच्छामि। गते पाठे स्तोश्चुनाश्चुः ष्टुनाष्टुः उदस्तास्तम्भोः पूर्वस्य डस्सीधुट् एतेषां सूत्राणां व्याख्यानं कृतमासीत्। अस्मिन् पाठे शितुक् नमोह्रस्वादचिङ्गमुन्नित्यं पुमक्कय्यं परे इत्येतेषां त्रयाणां सूत्राणां व्याख्या भवति। तत्र आदौ शितुक् इति सूत्रस्य व्याख्या प्रस्तूयते। अत्र शितुक् इति सूत्रं शि तुक् इति पदच्छेदः अत्र बोध्यः। तुगागमः विधीयते अनेन सूत्रेण। हेमपरे वा इत्यस्मात् सूत्रात् वा इति पदम् अनुवर्तते। नश्च इति सूत्रात् नः इति पञ्चम्यन्तं पदम् अनुवर्तते। तच्च पदम् अत्र सूत्रे षष्ठ्यन्ततया विपरिणमते च। तस्य पदस्य अत्र च सूत्रे पञ्चम्यन्तत्वेन स्वीकारे शि इत्यस्य सप्तम्यन्तत्वात् डस्सीधुट् इत्यादौ यथा उभयनिर्देशो पंचमी निर्देशो बलीयान् क्षन्तव्यः, उभयनिर्देशे पंचमी निर्देशो बलीयान् इति परिभाषया तत्र ढकारात् परस्य सस्य दुढागमस्यादित्यर्थः यथा सिद्धः, तथा अत्रापि नकारात् परस्य शकारस्य तुगागमस्यादित्यर्थः वक्तव्यः। परन्तु सा परिभाषा अत्र न प्रवर्तते। यतः पंचम्यन्तं पदं नः इति तदत्र षष्ट्यन्ततया परिणमते। शि इति सप्तमी नः इति पंचम्यन्तं पदं षष्ठ्यन्तत्वेन परिवर्तयति। यतः नश्च इत्यस्मिन् सूत्रे पंचम्यन्तस्य नः इति शब्दस्य अवकाशः लब्धः। अतः तत्र पंचम्यन्तत्वेन तस्य उपस्थित्या तत्र उभयनिर्देशे पंचमी निर्देशो बलीयान् इति परिभाषा संचारेण नकारात् परस्य सकारस्य दुढागमः इत्यर्थः सिद्ध्यति। तेन सन्थसः इत्यादीनि रूपाणि सिद्ध्यन्ति। तत्र पंचम्यन्तस्य सावकाशत्वात् तत्र सा परिभाषा प्रवर्तते। तस्मात् अनुवृत्तमपि पंचम्यन्तं पदं तत्र कश्चन तस्मै अवकाशः लब्धः तस्मै पंचम्यन्त पदाय इति कारणात् अत्र षष्ट्यन्ततया शि इति पदानुसारं परिवर्तते च। एवं च यत्र पंचम्यन्तस्य प्रयोजनं न सिद्धं तत्र सा परिभाषा प्रवर्तते। नश्च इत्यत्र पंचम्यन्तस्य प्रयोजनस्य सिद्धत्वात् अनुवृत्त्युत्तरं तत्पदं षष्ट्यन्ततया परिणमते। अतः शकारे परे नकारस्य तुग् वा स्यादित्येव अस्य सूत्रस्य अर्थः सिद्ध्यति। ततः परम् उदाहरणं पश्यामः। सन् शम्भुः इति स्थितिः। अत्र शकारे परे नकारस्य तुगागमः भवति। तुगागमस्य कित्वात् आद्यन्तौ टकितौ इति सूत्रानुसारम् अन्तावयवः सन् प्रवर्तते। एवं च नकारात् परत्र तुगागमः भवति। सन् शम्भुः इत्यत्र शकारे परे नकारस्य तुकि सन्त् शम्भुः इति जाते। तकारस्य जस्त्वेन दकारे, ततः परं दकारस्य स्तोश्चुनाश्चुः इति सूत्रेण चुत्वेन जकारे, जकारस्य खरिच इति सूत्रेण चकारे सञ्च शम्भुः इति जाते। नकारस्य चुत्वेन ञकारे सञ्च शम्भुः इति जाते। षष्ठोटी पदान्तात् झयः परस्य शस्य छो वा स्याद् अटि इत्यर्थकेन षष्ठोटी इति सूत्रेण शकारस्य विकल्पेन छकारादेशे सैञ्च छम्भुः इति जाते। झरोझरि सवर्णे इति सूत्रेण तुगागमस्थानिकस्य चकारस्य लोपे
सै छम्बुः इति रूपं सिद्ध्यति। लोपस्य वैकल्पिकत्वात् लोपाभावपक्षे सैञ्च छम्बुः इति रूपं सिद्ध्यति। षष्चोटीति सूत्रभीत छत्वस्य च वैकल्पिकत्वात् छत्वाभावपक्षे सैञ्च शम्भुः इति रूपं संपन्नम्। तुगागमस्य च वैकल्पिकत्वात् तुगागमभावपक्षे सन् शम्भुः इत्यवस्थायां स्तोश्चुनाश्चु इति सूत्रेण नकारस्य ञकारादेशे तुगागमस्य च वैकल्पिकत्वात् तुगागमाभावपक्षे सन् शम्भुः इति स्थिते नकारस्य स्तोश्चुनाश्चुः इति चुत्वेन ञकारादेशे सै शम्भुः इति रूपं संपद्यते। एवं च अत्र चत्वारि रूपाणि भवन्ति। सै छम्बुः इत्येकं रूपं, लोपाभावपक्षे सैञ्च छम्बुः इत्येकं रूपं, चत्वाभावपक्षे सैञ्च शम्भुः इत्येकं रूपं, तुगागमभावपक्षे सै शम्भुः इत्येकं रूपम् इति चत्वारि रूपाणि अत्र सिद्ध्यन्ति। अत्र कश्चन प्रश्नः मनसि जायते, किमर्थम् अनेन सूत्रेण तुगागमः विधीयते नकारमुद्दिश्य? डस्सि धुट् इत्यतः धुट् इति पदम् अनुवर्त्य शकारमुद्दिश्य धुडेव विधीयताम् इति। धुडागमस्य टित्वात् शकारनकारयोर्मध्ये धकारश्च भवति। शकारमुद्दिश्य दृढागमविधानात् टित्वात् शकारात् पूर्वत्र प्रवृत्तौ शकारनकारयोर्मध्ये अयं धकारः भवति। अभीष्टं यद्लक्ष्यं तच्च सिद्ध्यति इति। अतः दुडागमविधानं कुतो न इति प्रश्नः। दुडागमविधानं तु न युक्तम् अत्र, यतः धुटि सति तस्य परादित्वेन शकारात् पूर्वत्र तस्य संबंधे सति शम्भुः इत्यत्र शस्य षष्ठोटि इति सूत्रेण चकारो न स्यात्। पदान्तात् झयः परस्य शस्य छो वा स्यादटि इति तदर्थात् षष्ठोटि इति सूत्रस्य अर्थात् धुटि कृते तु शस्य पदान्तात् झयः परत्वाभावात् शस्य छो न स्यात्। अतः तुक् कृतः। तुकि तु नकारमुद्दिश्य तुकः प्रवृत्तत्वात् तस्मात् नकारात् परत्र तस्य सत्वात् तस्मिन् तकारे पदान्त झयित्वस्य सन्त इति तान्ते सत्वात् ततः परत्र शकारस्य चत्वात् शम्भुः इत्यत्र चत्व प्रवृत्तौ न किञ्चित् बाधकम्। अतः अत्र तुगागमः न कृतः अपितु दुढागमः कृतः। षष्ठोटि इत्यत्र पदान्तात् झयः परस्यैव शस्य छो विधानात् विरप्शम् इत्यादौ शस्य छत्वं न पदान्तात् झयः परत्वाभावः शस्य। अतः यदि अत्र तुगागमः स्यात् शकारमुद्दिश्य यदि दुढागमः स्यात् तर्हि अत्र पदान्तात् झयः परत्वं नास्ति इति शकारस्य चकारादेशो न स्यात्। अतः दुढागमविधानं न युक्तम् अपितु तुगागमविधानं नकारमुद्दिश्यैव तद्युक्तं वर्तते। अत्र पुनः आक्षेपः जायते, सैञ्च छम्भुः इत्यत्र शस्य छत्वं संपादितं, तत्र छत्व संपादनाय यदि तुक् क्रियते तर्हि कुर्वन् शेते इत्यत्र तुकि कृते कुर्वन्त शेते इति जाते पदान्ते तकारस्य सत्वात् नकारस्य पदान्ते असत्वात् पदान्तस्य इति सूत्रविहितः यः नस्य नत्वनिषेधः सः न स्यात् इति। अर्थात कुर्वन्त शेते इत्यत्र नकारस्य अट्कुप्पाङ्गं व्यवायेपि इति सूत्रेण मूर्धन्यादेश नकारस्यात् कुर्वन् शेते इत्यनिष्टं स्यात् इति आशयः। यदि तुगागमस्य विधानं भवति चेत् तत् तुगागम विधानपक्षे कुर्वन् शेते इत्यत्र तुगागमोत्तरं नस्य नत्वापत्तिः स्यात् पदान्तस्य इति नत्वनिषेधो न स्यात् इति प्रश्नः। तस्य समाधानमुच्यते, कार्यकालपक्षे असिद्धं बहिरंगमंतरंगे इति परिभाषायाः त्रिपाद्यां च प्रवृत्त्या तत्र बहिरंगत्वेन तुकः असिद्धत्वात् पदान्ते नस्य सत्वात् नत्वनिषेध प्रवृत्तौ न किंचित् बाधकं दृश्यते। शितुक् इदीदं तुगागम विधायकं शास्त्रं त्रैपादिकं बहिरंगं नस्य नत्वनिषेधकं सूत्रं सपाद सप्ताध्यायिस्तम अंतरंगम एवं च तस्मिन् अंतरंगे कार्ये कर्तव्ये कार्यकालपक्षे
त्रैपादिकस्य बहिरंगशास्त्रस्य सिद्धत्वेन असिद्धं बहिरंगमन्तरंगे इति परिभाषा दृष्ट्या बहिरंगस्य तुगागमस्य असिद्धत्वात् तत्र पदान्ते नकारः दृश्यते। अतः पदान्तस्थिति नत्वनिषेध प्रवृत्तौ न किंचित् बाधकं नत्वनिषेध प्रवर्तते कुर्वन्त इत्येव रूपं भवति। अस्तु, कार्यकालपक्षे असिद्धं बहिरंगमन्तरंगे इति परिभाषया कुर्वन्त शेते इत्यत्र नकारस्य नत्वनिषेधे संपादितेपि यतोद्देशपक्षे तु स्यादेव दोषः खलु इति प्रश्नः जातः। तस्य समाधानं पुनः उच्यते यत् यतोद्देशपक्षे स्तोश्चुनाश्चुः इति सूत्रस्य योगविभागः क्रियते। स्तोश्चुना इत्येकः योगः, श्चुः इत्यपरः योगः। स्तोश्चुना इत्यत्र रसाभ्यां नोणः समानपदे इत्यस्मात् सूत्रात् नः इति पदम् अनुवर्तते। नभाभूपु कमिगमिप्यायी वेपाम् इत्यस्मात् सूत्रात् न इति पदं च अनुवर्तते। तथा च श्चुना योगे स्तोः णत्वं न इति तदर्थः सिद्धः। सकारस्य तथा त थ द ध इत्येतेषां वर्णानां णत्व अप्राप्त्या स्तोश्चुना इति नत्वनिषेधकं सूत्रमिदं नकारार्थम् इति बोध्यम्। तर्हि सकारस्य तवर्गस्य च ग्रहणं श्चुः इति उत्तरस्मिन् सूत्रे अनुवृत्त्यर्थम्। एवं च स्तोश्चुना इति विभक्तेन अनेन सूत्रेण कुर्वन्त शेते इत्यत्र नस्य नत्वनिषेधः भवति। तदुत्तरं श्चुः इत्यस्मिन् सूत्रे स्तोश्चुना इति पदम् अनुवर्तते। तथा च सकारतवर्गयो शकारचवर्गाभ्यां योगे शकारचवर्गौ स्तः इति स च अर्थश्च सिद्धः। एवं च यतोद्देशपक्षेऽपि एतादृश योगविभागेन कुर्वन्त शेते इत्यत्र नस्य नत्ववारणे सिद्धे तुगागम विधानम् उचितमेव इति बोध्यम्। सञ्च शम्भुः इत्यत्र तुकः श्चुत्वस्य असिद्धत्वमाश्रित्य सञ्च शम्भुः इत्यत्र तुगागमस्य छुत्वस्य च उभयोरपि असिद्धत्वमाश्रित्य नश्चव्यप्रशान् इति सूत्रेण नकारस्य ऋत्वमाशङ्क्यते। अत्र सन्त सन् शम्भुः इत्यवस्थायां तुगागमः कृतः, तुगागमोत्तरं तत्र श्चुत्वेन तत्र प्रक्रिया उक्ता पूर्वं तकारस्य जस्त्वेन दकारः, तत्र दकारस्य श्चुत्वेन जकारः, ततः परं करिच इति सूत्रेण चर्त्वं। तर्हि सञ्च छम्भुः इति भवति। छत्वोत्तरं सञ्च छम्भुः इति रूपं जायते। तत्र नश्चव्यप्रशान् इति सूत्रदृष्ट्या नश्चव्यप्रशान् इति इदं सूत्रं त्रैपादिकं पूर्वत्र वर्तते, परन्तु शितुक् इति तावत् त्रिपाद्यामेव अस्मात् परत्र वर्तते। एवं जस्त्वं चर्त्वं छत्वम् इमानि सूत्राणि नश्चव्यप्रशान् इत्यस्मात् सूत्रात् परत्र पठितानि वर्तन्ते। अतः नश्चव्यप्रशान् इति सूत्रदृष्ट्या एतेषां कार्याणाम् असिद्धत्वात् तुगागमस्य चुत्वस्य असिद्धत्वात् चकारे परे नश्चव्यप्रशान् इति सूत्रे नकारस्य ऋत्वं स्यात्, ऋत्वं भवतु इत्याशंका। तत्तु न युक्तं। यथा वा स्तोश्चुनाश्चु इति सूत्रम् असिद्धं, शितुक् इति सूत्रम् असिद्धं नश्चव्यप्रशान् इति सूत्रदृष्ट्या, तद्वत् षष्ठोटी इति सूत्रमप्यसिद्धमेव, छत्वविधायकं तत्सूत्रमप्यसिद्धम्। अतः तत्र छकारो न दृश्यते अपि तु षकार एव दृश्यते इत्यतः छौपरकत्वाभावात् अत्र नकारस्य ऋत्व प्रवृत्तिरेव न भवति। अतः षष्ठोटी इति सूत्रविहित छत्वस्य असिद्धत्वात् छौपरकत्वाभावात् ऋत्वं नास्ति इति बोध्यम्। एवं च अत्र तुगागम विधानं युक्तमेव इति अयं विचारः अत्र स्तोश्चुना शितुक् इति सूत्रस्य विचारः अत्र समाप्यते। ततः परं ngमो ह्रस्वादचि ngमुन् नित्यम् इति सूत्रम् अधिकृत्य वयं पश्यामः। ngमो ह्रस्वादचि ngमुन् नित्यम् इति हि सूत्रम्। ngमः ह्रस्वात् अचि ngमुट् नित्यम् इति पदविभागः अत्र बोध्यः। पदस्य इत्यधिक्रियते, तच्च पंचम्यन्ततया परिणमते। ह्रस्वादिति ngमः इत्यत्र अन्वेति। ngम् इति प्रत्याहारः, तस्मिन् प्रत्याहारे ङ ण न एते वर्णाः अंतर्भवन्ति।
ngमुट् इति संज्ञायां कृतं टित्वं सामर्थ्यात् सम्मिभिः सह संबध्यते। ngम प्रत्याहारस्य कुत्रापि आगमत्वेन प्रवृत्ति असंभवात् तत्र संज्ञायां योजितं टित्वं तत्र व्यर्थं सत् ngम प्रत्याहार बोध्याः ये वर्णाः ङ ण न इति तैः सह संबध्यते। तथा च ngमुट् इत्यनेन ङुट् नुट् नुट् एते त्रयः आगमाः बोध्यन्ते। ngमः इति पंचम्यन्तं पदात् इत्यत्र अन्वेति विशेषणत्वात् तदन्तविधिः च भवति अत्र येन विधिस्तदन्तस्य इति सूत्रेण। अतः ngमन्तं पदम् इत्यर्थः लब्धः। तथा च ह्रस्वात् परो यो ngम तदन्तं यत् पदं तस्मात् परस्य अचः ngमुडागमस्यादित्यर्थः लब्धः। उभय निर्देशे पंचमी निर्देशो बलीयान् इति परिभाषाया संचारेण अचीति सप्तम्यन्तस्य षष्ट्यन्तत्वेन कल्पना भवति अत्र। अतः अचः ngमुडागमः इत्यर्थः सिद्धः। एवं च ह्रस्वात् परो यो ngम ह्रस्वात् यदि ङकारः परत्र भवेत् तर्हि ङकारान्तं पदं तस्मात् परत्र विद्यमानस्य अचः ङुडागमः। ह्रस्वात् परो यो णकारः नकारान्तं यत् पदं तस्मात् परस्य अचः णुडागमः। ह्रस्वात् परो यो नकारः तदन्तं यत् पदं तस्मात् परस्य अचः नुडागमः। इत्येवं रीत्या यथासंख्यम् अत्र ङुट् नुट् नुट् एते आगमाः प्रवर्तन्ते इति बोध्यम्। तथा च सूत्रार्थः अयं सम्पन्नः ह्रस्वात् परो यो ngम तदन्तं यत् पदं तस्मात् परस्य अचः ngमुडागमः स्यात् इति। इत ऊर्ध्वम् उदाहरणानि पश्यामः अस्य क्रमशः। प्रत्यङ् आत्मा इति स्थिते अत्र ङकारः पदान्ते वर्तते। ngमन्तं पदं ह्रस्वात् परश्च अयं ङकारः ngम वर्तते। ततः परत्र अच् च वर्तते। अतः ह्रस्वात् परो यो ngम तदन्तं पदं प्रत्यङ् इति ततः परस्य अचः आकारस्य ङुडागमः भवति। यतोहि ङकारात् परत्र अचस्तत्वात् अत्र ङुडागमः कर्तव्यः इति यथासंख्येन आगमस्य प्रवृत्तिः उक्ता। अतः प्रत्यङ् ङात्मा इति रूपं सिद्ध्यति। ततः परं सन् अच्युतः अत्र ह्रस्वात् परः ngम नकारः अस्ति तदन्तं पदं सन् इति ततः परस्य अचः अकारस्य नुडागमे कृते सन्नच्युतः इति रूपं सम्पद्यते। सुगण् ईशः इत्यत्र पूर्वोक्तवत् ह्रस्वात् परत्र णकारः ngम वर्तते ततः परत्र ईशः ईकारः अच् परत्र वर्तते। अतः तस्य ईकारस्य नुडागमे कृते सुगण्णीशः इति रूपं सिद्ध्यति। एतावता उदाहरणानि दृष्टानि। इतः परं सूत्रे अस्मिन् नित्यग्रहणं किमर्थम् इति विषयमधिकृत्य पश्यामः। ngमो ह्रस्वादचि ngमुन्नित्यम् इत्यत्र नित्यग्रहणं कृतं वर्तते। किमर्थमिदं नित्यग्रहणम्? इको यनचि आद्गुणः इत्यादौ नित्यग्रहणाभावेपि इकस्थाने यनादेशः नित्यं प्रवर्तते इत्यर्थापत्या अथवा अवर्णादचिपरे पूर्वपरयोरेकः गुण आदेशः नित्यं प्रवर्तते इत्यर्थापत्या नित्यग्रहणं विनापि तद्वत् अत्रापि नित्यग्रहणं विना सः अर्थः प्रतीयते एव। तर्हि नित्यग्रहणं किमर्थम् इति प्रश्नस्य आशयः। हेमपरे वा मय उयो वो वा इति सूत्रद्वयं वर्तते। विकल्पेन कार्यविधायकं सूत्रमिदम्। इदं सूत्रं ngमो ह्रस्वादचि ngमुन्नित्यम् इति अनयोः सूत्रयोर्मध्ये पतितः वर्तते। मयौयो वो वा इत्यतः प्राक् ngमो ह्रस्वादचि ngमुन्नित्यम् इति सूत्रं वर्तते। एवं च अनयोर्विकल्पयोर्मध्ये अस्य सूत्रस्य पाठादेव अस्य नित्यत्वं गम्यते। मयौयो वो वा इति सूत्रे वाग्ग्रहणात् ततः पूर्वस्मिन् सूत्रे वाग्ग्रहणस्य निवृत्तिं ज्ञापयति। हेमपरे वा इत्यस्मात् सूत्रात् वाग्ग्रहणम् अनुवर्तते इत्युक्तम्। तच्च वाग्ग्रहणं ngमो ह्रस्वादचि ngमुन्नित्यम् इत्यत्र नानुवर्तते यत्तावत् सूत्रं मयौयो वो वा इत्यतः प्राग् पठितं वर्तते। यदि ngमो ह्रस्वादचि ngमुन्नित्यम् इत्यस्मिन् सूत्रेपि हेमपरे वा इत्यतः वाग्ग्रहणम् अनुवर्तेत तर्हि ततः अपि तदुत्तरस्मिन् सूत्रे मयौयो वो वा इत्यस्मिन् सूत्रे च वाग्ग्रहणस्य अनुवृत्तिः सम्भाव्यते।
एवं सति पुनः तत्र मयमुञो वो वा इत्यत्र वाग्रहणम् अनर्थकं भवति। विकल्प विधानाय पुनः तत्र वाग्रहणं कर्तव्यम् आपतितं मयमुञो वा इति सूत्रेण। हेमपरे वा मयमुञो वो वा इत्यनयोः सूत्रयोः मध्ये पाठात् मयमुञो वो वा इत्यतः पूर्वत्र अस्य च पाठात् ततः वाग्रहणस्य निवृत्तेः कारणादेव मयमुञो वो वा इत्यस्मिन् सूत्रे वाग्रहणं कर्तव्यम् आपतितम्। अतः विकल्पद्वयमध्ये पाठात् अस्य नित्यत्वं गम्यते। किमर्थमत्र नित्यग्रहणम् इति प्रश्नस्य च आशयः। पुनः अत्र अवान्तराशंका जाता। हेमपरे वा मयमुञो वो वा इत्यनयोः सूत्रयोः मध्ये पाठात् न परेणः इति सूत्रस्य च नित्यत्वं स्यात्। हेमपरे वा मयमुञो वा इत्यनयोः सूत्रयोर्मध्ये न परेणः इति सूत्रं च वर्तते, नृन्पे इति सूत्रं च वर्तते। तर्हि तयोरपि नित्यत्वं स्यात्। इष्यते तु तयोः सूत्रयोरपि वैकल्पिकत्वम् इति चेत् न। स्वरितत्वबलात् अनुवर्तमानस्य वाग्रहणस्य पुनः वाग्रहणात् वाग्रहण निवृत्तिः स्व अनन्तरे एव कल्पना क्रियते, न तु तस्मादपि पूर्वस्मिन् सूत्रे। एवञ्च न परेणः इत्यत्र वाग्रहण निवृत्ति कल्पने प्रमाणं नास्ति। अतः मयमुञो वा इत्यत्र वाग्रहणात् अस्मिन् सूत्रे वाग्रहण निवृत्ते कल्पनायाः युक्तत्वात् तेनैव पुनः वाग्रहणेन अस्य नित्यत्वे सिद्धे नित्यग्रहणं स्पष्टार्थम्। ततः परम् अत्र आशंका कश्चन जायते। कुर्वन् आस्ते इत्यत्र नुडागमे कृते कुर्वन् नास्ते इति रूपं सम्पद्यते। नमुटः परादित्वादेव कुर्वन् इत्यत्र पदान्तस्य इति सूत्रेण नस्य नत्वनिषेधः सिद्ध्यति। अस्य नस्य नत्वप्रतिषेधार्थमेव ङमोह्रस्वादचि ङमुन्नित्यम् इति सूत्रं विहाय ङमोह्रस्वादचि द्वे इति न सूत्रितं पाणिनिना। द्वित्वे कृते तु ङमः अत्र परस्य नकारस्य पदान्तत्वेन पूर्ववर्तिनः नकारस्य पदान्ते अवर्तमानत्वात् नत्वनिषेधः न स्यात्। परस्य नत्वविधायक शास्त्रस्य दृष्ट्या पूर्वस्य नुडागमस्य सिद्धत्वात् नत्वमत्र दुर्वारं स्यात्। अतएव परादित्वं कृतं ङमुडागमस्य। येन कुर्वन् नास्ते इत्यत्र कुर्वन् इत्यत्र नकारस्य नत्वनिषेधः स्यात्। यत्तोक्तं कैश्चित् बहिरंग परिभाषया अंतरंग नत्वदृष्ट्या बहिरंगस्य नुटः असिद्धत्वात् नस्य नत्वस्य प्राप्तिरेव न अत्र इति। अतः ङमुटः परादित्व विधानम् अनावश्यकम्। ङमोह्रस्वादचि द्वे इति सूत्र अकरणं च न युक्तम् इति। तन्न यतोद्देशपक्षे त्रिपादीस्थशास्त्राणाम् असिद्धत्वात् परिभाषायाः अप्रवृत्तिरेव। एवं च यतोद्देशपक्षे दोषस्य समुद्भवात् ङमुटः परादित्वं विहितमिति बोध्यम्। अत्र कश्चन प्रश्नः समुदेति। परमौ च तौ दण्डिनौ परमदण्डिनौ इति रूपम्। अत्र परमदण्डिन् औ इत्यवस्थायाम् उत्तरपदस्य प्रत्ययलोपे प्रत्ययलक्षणेन पदत्वं सम्पाद्य ङमन्तात् पदात् परत्र अचः औकारस्य सत्वात् तस्य औकारस्य नुडागमः भवतु इत्याशंका। अत्र दीक्षितः इत्थं समादधाति। उत्तरपदत्वे चापदाद्विधौ इति वार्तिकं वर्तते। अनेन वार्तिकेन परमदण्डिन् औ इत्यत्र औकारस्य नुडागमः न इति। इदं वार्तिकं न लुमताङ्गस्य इति सूत्रे भाष्ये पठितं वर्तते। अतः इदं वार्तिकं प्रत्ययलक्षण निषेधकं वार्तिकम्। उत्तरपदस्य प्रत्ययलक्षणेनैव प्रत्ययलक्षणेन पदत्वं न भवति। उत्तरपदस्य पदत्वे कर्तव्ये प्रत्ययलक्षणं न इति तद्वार्तिकस्य अर्थात् प्रत्ययलक्षणाभावात् उत्तरपदस्य पदत्वे कर्तव्ये प्रत्ययलक्षणाभावात् उत्तरपदस्य पदत्वं च न सिद्ध्यति। एवं च दण्डिन् इत्यस्य पदत्वाभावात् ङमन्तपदात् अत्र च औकारस्य परत्वाभावात् नात्र नुट् इति औकारस्य नुडागमः वारितः। अस्मिन् वार्तिके अंशद्वयं वर्तते। उत्तरपदस्य पदत्वे प्रत्ययलक्षणं न इत्येकम्। उत्तरपदस्य पदत्वं सम्पाद्य पदस्य आदिभूतस्य यदि कार्यं कर्तव्यं तदा प्रत्ययलक्षण निषेधो न प्रत्ययलक्षणं भवति इत्यपरम्।
एवं च उत्तरपदस्य पदत्वं सम्पाद्य प्रत्ययलक्षणेन पदस्य अन्तिमभूतस्य यदि कार्यं कर्तव्यं तर्हि तदा प्रत्ययलक्षण निषेधः भवति। प्रत्ययलक्षणाभावात् उत्तरपदस्य पदत्वं न पदान्तकार्ये। अतएव परमवाचा परमवाचौ परमगोदुहौ इत्यादिषु पदान्तनिमित्तकेषु कुत्वढत्वादिकार्येषु कर्तव्येषु प्रत्ययलक्षण निषेधेन उत्तरपदस्य पदत्वाभावेन पदान्ते हकारचकारादीनाम् असत्वात् कुत्वढत्वादीनां प्रवृत्तिर्न भवति। किंच अतएव परमदण्डिन औ इत्यत्र च नलोपस्य पदान्तकार्यत्वात् तस्मिन् नलोपे कर्तव्ये नलोपः प्रातिपदिकान्तस्य इति सूत्रेण प्रत्ययलक्षण निषेधेन उत्तरपदस्य पदत्वाभावेन नकारस्य च पदान्ते अवर्तमानत्वात् नलोपः प्रातिपदिकान्तस्य इति सूत्रेण नकारलोपो न। एवं च एतद्वार्तिक सद्भावात् उत्तरपदे च पदादिविधौ इति वार्तिक सद्भावात् परमदण्डिनौ इत्यत्र नुड् नास्ति इति दीक्षितः। परन्तु अत्र शब्दरत्नकृत ईषद् विप्रतिपद्यते। अत्र उत्तरपदत्वे च पदादिविधौ इति हि प्रत्ययलक्षण निषेधकं वार्तिकम् उत्तरपदस्य कार्यत्वे सत्येव प्रवर्तते। एवं सति परमदण्डिनौ इत्यत्र नुडागमः उत्तरपदस्य न प्रवर्तते अपितु प्रत्ययस्य इत्यतः अत्र लक्ष्ये अनेन वार्तिकेन प्रत्ययलक्षण निषेधः दुर्लभः। परमवाचौ परमगोदुहौ इत्यादौ तु कुत्वढत्वयोः उत्तरपदस्य प्रवर्तमानत्वात् तत्र कुत्वढत्वयोः कर्तव्ययोः प्रत्ययलक्षण निषेधः प्रवर्तते एव। प्रकृते तु नुटः उत्तरपदस्य नास्ति इत्यतः अपितु प्रत्ययस्य सह नुडागमः इत्यतः अत्र प्रत्ययलक्षण प्रतिषेधाभावे नुट् कथं वार्यते इति चेत् उच्यते। उञिच पदे इत्यतः पदे इत्यनुवर्तते। अचीति तद्विशेषणं भवति। विशेषणत्वात् अजादेः पदस्य ङमुट् इत्यर्थः क्रियते। एवं च ह्रस्वात् परो यो ङम् तदन्तं यत्पदं तस्मात् परस्य अजादेः पदस्य ङमुडागमः इत्यर्थः क्रियते। एवं च औकारस्य तत्र प्रत्ययत्वात् पदत्वाभावात् न तस्य नुट् इति बोध्यः। अयं भेदः शब्दरत्नकृत दीक्षिताशयोः। एवं च अत्र उत्तरपदत्वे च पदादिविधौ इति वार्तिकेन परमदण्डिनौ इत्यत्र नुडागमवारणं न संभवति। अत्र अचिपदानुवृत्त्या एव तत्र नुडागमस्य वारणं कर्तव्यम् इत्यभिप्रायः। एतावता अस्य सूत्रस्य व्याख्या समाप्ता। इतः ऊर्ध्वं पुमक्कय्यं परे इति सूत्रम् अधिकृत्य पश्यामः। पुमक्कय्यं परे इति हि सूत्रम्। पुमः इति पुंसु शब्दस्य संयोगान्तस्य लोपः इति सूत्रेण सलोपोत्तरं पुम् इति मान्तस्य अनुकरणम्। तस्य षष्ट्यन्तनिर्देशोऽयं पुमः इति। मतु असोरु संबुद्धौ छन्दसि इत्यतः रुः इत्यनुवर्तते। पुमः कै अम्परे इति पदच्छेदः। अम्परः यस्मात् अम्परः तस्मिन् अम्परे खै इति तद्विशेषणम्। एवं च अम्परे खै पुमः मस्य रुः स्यात् इति सूत्रार्थः सिद्धः। अम्फरक खै परे पुमः मस्य रुः स्यात् इति सूत्रार्थः संपद्यते। अतः उदाहरणं पश्यामः। पुमांश्चासौ कोकिलः पुंस्कोकिलः। पुंस् कोकिल इति स्थिते संयोगान्तस्य लोपः इति सूत्रेण सस्य लोपे पुं कोकिल इति जाते। अनेन सूत्रेण मकारस्य स्थाने रुत्वे अनुबन्धलोपे पुर् कोकिलः इति जाते। अत्रानुनासिकः पूर्वस्य तु वा इति सूत्रेण लोः पूर्वस्य उकारस्य सानुनासिके उकारे कृते पुर् कोकिलः इति जाते। रेफस्य विसर्गे विसर्जनीयस्य सः इति सूत्रेण विसर्गस्य सत्वे प्राप्ते सत्वं बाधित्वा ककारपरकत्वात् कुप्मौकः पौच इति सूत्रेण विसर्गस्य जिह्वामूलीये प्राप्ते जिह्वामूल बाधनार्थं संपुंकानां सोवक्तव्यः इति वार्तिकेन जिह्वामूल्यं बाधित्वा विसर्गस्य सत्वे पुंस्कोकिलः इति रूपं सिद्ध्यति। अथवा पुंसु शब्दस्य
पूयो डुम्सुन् इत्यौनादिक सूत्रेण पूयि धातोः डुम्सुन् प्रत्यये कृते अनुबन्धलोपे पू उम्स् इति जाते डित्व सामर्थ्यात् टेः लोपे पुंस् शब्दः निष्पन्नः भवति। एवं च पुंस् शब्दः व्युत्पन्नः इति कश्चन पक्षः। पुंस् इति अव्युत्पन्नं प्रातिपदिकम् इत्यपरः पक्षः। च पुंस् शब्दः व्युत्पन्नः, व्युत्पन्नो नाम यत्र प्रकृति प्रत्यय विभागः संभवति सः व्युत्पत्ति पक्षः इति, यत्र प्रकृति प्रत्यय विभागः न संभवति सः अव्युत्पत्ति पक्षः इति भेदः। च पुंस् शब्दः व्युत्पन्नः इति पक्षे, अर्थात् पूयि धातोः डुम्सुन् प्रत्यये कृते पुंस् शब्दः निष्पन्नः इति, तर्हि अत्र प्रकृति प्रत्यय विभागः संभवति। एवं सति पुंस् शब्दः व्युत्पन्नः इति स्वीक्रियते। नास्ति पुंस् इति अव्युत्पन्नमेकं प्रातिपदिकं, तत्र प्रकृति प्रत्यय विभागः न संभवति, पुंस् इति भिन्नमेव किञ्चित् प्रातिपदिकम् इत्यस्मिन् पक्षे तद् अव्युत्पन्नः अव्युत्पत्ति पक्षः सिद्धः। च पुंस् शब्दः व्युत्पन्नः इति पक्षे तत्र मस्य ऋत्वे विसर्गे च कृते तत्र विसर्गस्य प्रत्ययावयवत्वात् इदुदुपदस्य च प्रत्ययस्य इति सूत्रेण शत्वे अप्राप्ते जिह्वामूलीये प्राप्ते संपुंकाणां सोवक्तव्य इति वार्तिकेन सकारः। अव्युत्पन्न पक्षे तु पुंस् शब्दस्य तत्र मकारस्य स्थाने प्रवृत्तस्य विसर्गस्य प्रत्ययावयवत्वाभावात् इदुदुपदस्य च प्रत्ययस्य इति सूत्रेण शत्वे प्राप्ते शत्वभादनार्थं संपुंकाणां सोवक्तव्य इति वार्तिकमारब्धं, तेन वार्तिकेन सकारः सिद्ध्यति। एवं च पुंस् कोकिलः इति रूपं सिद्ध्यति पक्षद्वयेपि। एवं च इदं वैलक्षण्यं वर्तते पुंस् शब्दस्य व्युत्पत्तिपक्ष अव्युत्पत्तिपक्ष स्वीकारे सूत्राणां प्रवृत्तिः ईषद् विद्यते। व्युत्पत्तिपक्ष स्वीकारे इदुपदस्य च प्रत्ययस्य सूत्रेण शत्वे अप्राप्ते जिह्वामूल्यस्य प्राप्तिवारणार्थं संपुंकाणां सोवक्तव्य इति वार्तिकम्। अव्युत्पत्तिपक्षे इदुपदस्य च प्रत्यय सूत्रेण शत्वे प्राप्ते तद्बाधनार्थं संपुंकाणां सोवक्तव्य इति वार्तिकम् इति भेदः बोध्यः अत्र। ततः परम् अत्र एकं वार्तिकं पठितं वर्तते ख्यायादेशेन इति, तद्वार्तिकम् अधिकृत्य किञ्चित् उच्यते। पुंख्यानं पुंसः ख्यानं पुंख्यानम् इति अत्र अंपरक खयस्सत्वात् मकारस्य ऋत्वं प्राप्तं। च पुंख्यानम् इत्यत्र ख्यायादेशेन इति वार्तिकेन ऋत्वं प्रतिषिध्यते। एवं च अतः मकारस्य ऋत्वं न पुंख्यानम् इत्येव रूपं भवति। परन्तु भाष्यकारेण वार्तिकमिदं प्रत्याख्यातं। कथमिति चेद् उच्यते चक्षिन् धातोः स्थाने क्षाय् आदेशः विहितः न तु ख्याय्। पाणिनिना तु चक्षिणख्याय् इति सूत्रं कृतं। ख्यानम् इत्यत्र चक्षिन् धातोः ल्युट् प्रत्यये कृते आर्धधातुकपरत्वात् चक्षिणख्याय् इति सूत्रेण ख्यायादेशे ल्युडादेशस्य युकारस्य अनादेशे ख्यानम् इति रूपम्। परन्तु भाष्यकारः ख्यायादेशं त्यक्त्वा क्षाय् आदेशं विदधाति। एतादृश क्षायादेश विधानेन वार्तिकमिदं प्रत्याख्यातं भाष्यकारेण। तस्य क्षायादेशस्य शकारस्य स्थाने क्षायशस्य यो वा इति वार्तिकेन यकारादेशो विधीयते त्रिपाद्यां नत्वविधायक शास्त्रोत्रम्। अर्थात् त्रिपाद्यां नत्वविधायकानि शास्त्राणि वर्तन्ते रसाभ्याणोण समानपदे अट्कुव्वाङ् व्यवायेपीति। एतद् नत्व प्रकरणोत्तरं वार्तिकमिदं पठितं क्षायशस्य यो वा इति। इदं वार्तिकं किं करोति क्षायादेशस्य शकारस्य यकारादेशं विकल्पेन विदधाति। इदं वार्तिकं नत्व प्रकरणोत्तरं वर्तते। एवं च किं भवति पुंख्यानम् इत्यत्र ऋत्वे कर्तव्ये उपदेशे उपदेशावस्थायाम् अत्र आदेशे शकारः अस्ति। तस्य शकारस्य च यकारादेशः भवति क्षायशस्य यो वा इति वार्तिकेन अनन्तरम्। एवं च अस्याम् अवस्थायां पुंख्यानम् इत्यत्र ऋत्वे कर्तव्ये त्रैपादिकस्य शस्य यत्वविधायक शास्त्रदृष्ट्या असिद्धत्वात् तत्र ऋत्वविधायक शास्त्रदृष्ट्या शकारस्य दर्शनात् अंपरक खैपरकत्वाभावात् पुंख्यानम् इत्यत्र ऋत्वस्य प्राप्तिरेव न इति। तत्र ख्यायादेशे परे ऋत्व निषेधार्थं प्रारब्धं वार्तिकं प्रत्याचक्यो भाष्यकृत्। एवं च चक्षिणः क्षायादेश विधानेन तदवयव शकारस्य यत्वविधायक शास्त्रस्य त्रिपाद्यां पाठेन च वार्तिक प्रत्याख्यानम् इदं कृतम्। अपि च चक्षिणः क्षायादेश विधानस्य अन्यानि प्रयोजनानि च साधितानि।
क्षायादेश विधानस्य चत्वारि प्रयोजनानि वर्तन्ते। तानि च प्रथमं प्रयोजनं सुप्रख्येन निर्वृत्तं नगरं सौप्रख्यं। तत्र भवः सौप्रख्ये भवः इत्यर्थे तत्र भवः इत्यर्थे सौप्रख्य शब्दात् धन्वयोपदाद् उञ् इति सूत्रेण उञ् प्राप्तः सः नेष्टः अत्र। परन्तु धन्वयोपदाद् उञ् इति सूत्रदृष्ट्या यत्वस्य त्रैपादिकत्वेन असिद्धत्वात् शकारस्य दर्शनात् योपधत्वाभावात् तस्य शब्दस्य उञ् न भवति इति एकं प्रयोजनम्। ततः परं पुंक्षीरम् इत्यत्र परक खैपरकत्वाभावात् पुमः अस्य न रुत्वं, पुंदासः इत्यत्र खैपरकत्वाभावात् मस्य रुत्वं नास्ति इति अत्र दलसार्थक्यस्य प्रयोजनम् उच्यते। खैपरकत्वेपि अम्परक खै नास्ति इति कारणात् पुंक्षीरम् इत्यत्र रुत्वं न, पुंदासः इत्यत्र खैपरकत्वाभावात् पुमः मस्य रुत्वं न इति तत्र अम्परे इति शब्दस्य तथा खै इति शब्दस्य च दलसार्थक्यमिदम्। इत ऊर्ध्वं पुंख्यानम् इत्यत्र अम्परक खैपरकत्वाभावात् पुमः मस्य रुत्वं प्राप्तं परन्तु नेष्टम्, अतः वार्तिकमारब्धं ख्यायादेशे न इति। अथ द्वितीयं प्रयोजनम् आख्यातम् इत्यत्र निष्ठानकारस्य निष्ठातकारस्य नकारादेशश्च न। आङ् उपसर्गपूर्वक चक्षिन् धातोः निष्ठा प्रत्यक् तप् प्रत्यय क्रियते। आर्धधातुक परकत्वात् चक्षिन् धातोः ख्यायादेशः विधीयते। ख्यायादेश विधाने आख्यात इति जायते। इदानीं धातोः आकारान्तत्वात् संयोगादित्वात् यन्वत्वाच्च संयोगादेरातो धातोर्यन्वतः इति सूत्रेण निष्ठातकारस्य नकारादेशः प्राप्तः। परन्तु चक्षिणः क्षायादेश विधानेन अत्र निष्ठातकारस्य नत्वस्य प्राप्तिर्न। अत्र संयोगादेरातो धातोर्यन्वतः इति सूत्रेण निष्ठातकारस्य नकारादेशः प्राप्नोति। संयोगादिः आकारान्तः यन्वाञ्च यः धातुः ततः परस्य निष्ठातकारस्य नकारादेशो विधीयते तेन सूत्रेण। ख्यायः उपदेशावस्थायां शोपधत्वात् ततः परं ख्यायशस्य यो वा इति सूत्रेण यत्वं क्रियते। यत्वोत्तरम् आख्यातम् इति जातं। तत्र नत्वविधायकशास्त्रदृष्ट्या यत्वस्य त्रैपादिकत्वेन असिद्धतया नत्वविधायकशास्त्रदृष्ट्या तत्र शकारस्य दर्शनात् धातोः यन्वत्ता विरहात् न अत्र निष्ठानत्वस्य प्राप्तिः। एवं च क्षायादेश विधानेन निष्ठानत्वं वार्यते इति। एवं च आख्यातम् इत्यत्र नत्वं न इति। तद्वारा नध्याख्या प्रमूर्छिमदाम् इत्यस्मिन् सूत्रे ख्याग्रहणं च त्यक्तुं शक्यम्। तत्र ख्या धातोः परत्र विद्यमानस्य निष्ठातकारस्य नत्वनिषेधौ भवति इति तस्य सूत्रस्य अर्थः। निष्ठातकारस्य नत्वनिषेधार्थं तत्सूत्रमारब्धं तत्र ख्या धातुः गृहीतः। यदि इत्थं क्षायादेश विधानेन ख्या धातुस्थले निष्ठातकारस्य नत्वे वारिते तत्र ख्याग्रहणं च त्यक्तुं शक्यम् इति। अत्र अवान्तराशंका कृता। तस्मिन् सूत्रे नध्याख्या प्रमूर्छिमदाम् इत्यस्मिन् सूत्रे ख्या प्रकथने इति धातो ग्रहणं स्यात्। एवं च तत्र तस्मात् धातोः तप् प्रत्यये कृते तत्र निष्ठातकारस्य नत्ववारणार्थं तत्र ख्याग्रहणं स्यात् इत्याशंका। तस्य ख्या प्रकथने इति धातोः आर्धधातुके परे प्रयोगो न भवति। तस्य धातोः सार्वधातुक मात्र विषयत्वात् तस्य धातोः सार्वधातुकस्थले एव प्रयोगदर्शनात् निष्ठा प्रत्ययस्य आर्धधातुकत्वात् तस्मिन् परे ख्या प्रकथने इति धातोः प्रयोगस्यैव संभवः नास्ति। तर्हि तस्य धातोः आर्धधातुकस्थले प्रयोग एव नास्ति इत्यत्र किं प्रमाणम् इति चेत् उच्यते सस्थानत्वं नमख्यात्रे इति अत्र क्षायादेश प्रयोजन परिगणन वार्तिकस्य एकदेशः वर्तते। तत्र चत्वारि प्रयोजनानि उक्तानि। इदं चतुर्थं प्रयोजनं सस्थानत्वं नमख्यात्रे इति। इदमेव अत्र प्रमाणं भवति। ख्या प्रकथने धातोः सार्वधातुके एव प्रयोगो भवति न तु आर्धधातुके इति। सस्थानत्वं नाम किं? जिह्वामूलीयः इति प्राचां संज्ञा सा अत्रापि स्वीक्रियते।
नमख्यात्रे इत्यस्मिन् लक्ष्ये जिह्वामूलीयवारणं प्रयोजनम् इत्युक्तम्। तत्र क्षायादेशे कृते सति तत्र नमः ख्यात्रे इत्यवस्थायाम् अत्र जिह्वामूलीय विधायक शास्त्र दृष्ट्या कुप्पौ कप्पौ च इति शास्त्र दृष्ट्या तत्र खकारात् परत्र यकारो नास्ति, शकारः दृश्यते इति। अतः तत्र शकार दर्शनात् शर्परे विसर्जनीयः इति सूत्रेण विसर्गस्य विसर्गः प्राप्नोति। शर्परे विसर्जनीयः इत्यस्य अयमर्थः शर्परे खरि विसर्गस्य विसर्गो भवति इति। एवं च तत्र शर्परे विसर्जनीयः इति सूत्रदृष्ट्या शकारस्य दर्शनात् शर्परक खरः अत्र सत्वात् विसर्गस्य विसर्गस्य स्थाने विसर्गः प्रवर्तते। कुप्पोः परत्र दर्शनात् जिह्वामूलीयश्च प्रवर्तते, परन्तु जिह्वामूलीयं बाधित्वा शर्परे विसर्जनीय इति सूत्रेण विसर्गो भवति, नमः ख्यात्रे इति रूपं सिद्ध्यति। तत्र जिह्वामूलीयवारणं प्रयोजनं क्षायादेशस्य इत्युक्तम्। एतदर्थ प्रतिपादकं सस्थानत्वं नमख्यात्रे इति वार्तिकं। ख्या प्रकटने धातोः सार्वधातुक मात्र विषयत्वे कथं प्रमाणं स्यात् इति चेद उच्यते। ख्या प्रकटने धातोः आर्धातुके यदि प्रयोगः स्यात् तस्मात् धातोः त्रिचि ख्यात्रे इति रूप संभवात् तद्रूपमादाय नमः ख्यात्रे इत्यत्र जिह्वामूल्य स्यादेव। अत्र शर्परे विसर्जनीय इति सूत्रेण विसर्गश्च न भवति, यतोहि शर्परक खर्परत्वाभावात्। नायं यकारः शकारस्थानिकश्च, अतः ख्या प्रकटने धातुमादाय नमख्यात्रे इत्यत्र जिह्वामूल्यस्य दुर्वारत्वात् जिह्वामूलीयवारणपरं नमख्यात्रे इत्यत्र जिह्वामूलीयवारणपरकं वार्तिकम् इदम् असंगतमेव स्यात्। अतः तस्य असंगतिः यथा न स्यात् तदनुसारेण ख्या प्रकथने धातोः सार्वधातुकमात्र विषयत्वकल्पनमेव उचितम्। एवं च तृच् प्रत्यय आर्धातुकः तस्मिन् परे ख्या प्रकथने धातोः प्रवृत्तिरेव न, चक्षिन् धातुरेव प्रयोक्तव्यः। तस्य स्थाने क्षायादेशो विधीयते। तस्य शोपधत्वात् शर्परक खर्परकत्वात् तत्र विसर्ग एव प्रवर्तते इति नमख्यात्रे इत्यभिष्टं सिद्ध्यति। एवं च क्षायादेश विधानेन आख्यातमित्यत्र निष्ठानत्वं वार्यते। तत्प्रयोजनत्वेन च नद्याख्या प्रूमूर्च्छिमदाम् इत्यस्मिन् सूत्रे ख्याग्रहणं च न कर्तव्यम् इति प्रयोजनं सिद्ध्यति। ततः परं तृतीयं प्रयोजनं वर्तते पर्याख्यानम् इति। अत्र नस्य णत्वं च वार्यते क्षायादेश विधानेन। परि आंग उपसर्गद्वय पूर्वकात् चक्षिन् धातो ल्युटि अनुबन्धलोपे अनादेशे क्षायादेशे तदवयवस्य शस्य यत्वे कृते क्षायशस्ययो वा इति वार्तिकेन पर्याख्यानम् इति जातम्। तत्र कृत्यचः इति सूत्रेण नत्वं प्राप्नोति परन्तु न भवति। तद्दृष्ट्या कृत्यचः इति सूत्रदृष्ट्या त्रैपादिकस्थस्य वार्तिकस्य क्षायशस्ययो वा इति यत्वविधायकस्य वार्तिकस्य असिद्धत्वात् अट् भिन्नेन शकारेण तत्र व्यवधानात् अथवा अट् कवर्ग पवर्ग आंग नुम् भिन्नेन शकारेण तत्र व्यवधानात् कृत्यचः इति सूत्रेण नत्वस्य प्राप्तिरेव न। अतः पर्याख्यानम् इत्यत्र नस्य नत्ववारणं क्षायादेश विधानस्य प्रयोजनम् इति। अतः इदं तृतीयं प्रयोजनं। चतुर्थं प्रयोजनं तावत् नमख्यात्रे इत्यत्र जिह्वामूलीयवारणम् इत्युक्तं। तदत्र पूर्वमेव निरूपितम्। एवं च क्षायादेश विधानेन इमानि चत्वारि प्रयोजनानि सिद्ध्यन्ति। क्षायादेश विधानम् आधारीकृत्यैव ख्यायादेशेन इति वार्तिकं च प्रत्याख्यातं वर्तते भाष्यकारेण इति बोध्यम्। यत्तु माधव हरदत्तादिभिः उक्तं ख्याधातुरपि शोपध एव इति यत्त्वविधानं च उभयो धातो भवति इति तन्न सार्वधातुकेपि क्षादि प्रयोगापत्तिः। यदि ख्या प्रकटने धातुरपिକ୍ଷା शोपधः इति स्वीक्रियते तर्हि ख्याति ख्यातः इति तं धातुमादाय सार्वधातुकस्थलेपि ख्यातिः ख्याति इति प्रयोगो न स्यात्, क्षाति इति प्रयोगः स्यात्। सार्वधातुकेपि शकारस्य श्रवणं स्यात् इत्यनिष्टम्। अतः माधवदत्त हरदत्तादिभिरित्युक्तं ख्याधातुरपि शोपदः इति तन्न युक्तम्। अतः ख्या प्रकटने इति सः धातुः योपदः भिन्नः। अयं चक्षिणस्थाने ख्यायादेशं विहाय क्षायादेशश्च विहितः। तद्वारा चत्वारि प्रयोजनानि साधितानि इति च अत्र प्रतिपादितं वर्तते।